नमस्ते प्रियप्रेक्षकाः। अत्र श्रीमद्वेदव्यासेन विरचितायाः भगवद्गीतायाः अर्जुनविषादयोगमिति प्रथम अध्यायात् समुद्धृतः 37 श्लोकः अहमत्र पठामि। तस्माद्नार्हः वयं हन्तुं धार्तराष्ट्रान् स्वबान्धवान् स्वजनं हि कथं हत्वा सुखिनः स्याम माधव। अथ श्लोकस्य अस्य पदच्छेदः। तस्माद् न अर्हाः वयं हन्तुं धार्तराष्ट्रान् स्वबान्धवान् स्वजनं किं कथं हत्वा सुखिनः स्याम माधव। अथ श्लोकस्य अन्वयः। हे माधव, तस्माद् वयं स्वबान्धवान् धार्तराष्ट्रान् हन्तुं न अर्हाः हि स्वजनं हत्वा कथं सुखिनः स्याम। अथ श्लोकस्य अस्य सारांशः। अर्जुनः कृष्णं प्रति इत्थं सविषादं ब्रवीति। हे कृष्ण, अतः युद्धे इमान् बान्धवादीन् कौरवान् हन्तुं वयं न अर्हाः। स्वजनान् बन्धून् च हत्वा वयं कथं सुखिनः भविष्यामः। धन्यवादः।